ओम श्रीमद्भागवत महात्म्ये अथ चतुर्थोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः काञ्चीकलापरुचिरोल्लसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिर्मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिताः। तदा जय जयारावो रसपुष्टिर्लौकिकी चूर्णप्रशूनवृष्टिश्च मुहुशङ्खरवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यं ब्रवीत् अलौकिकोऽयं महिमा मुनीश्वरा सप्ताहजन्योऽद्य विलोकितो मया मूढाशठाये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतोऽन्यलोके ननु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अघौघविध्वंसकरं तथैवं कथा समानं भुवि नास्ति चान्यत् के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीन मार्गः। कुमारा ऊचुः ये मानवा पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धाः कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनाः पितृमातृदूषकास्त्रीष्णाकुलाश्चाश्रमधर्मवर्जिताः ये दाम्भिकामत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाश्छलछद्मकारिणः क्रूरा पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शठाहठेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्याम इतिहासपुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वं भूत्पत्तनमुत्तमं यत्र वर्णाश्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रौतस्मार्तेषु निष्णातो द्वितीय इव भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया धुन्धुलीस्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा
लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका शूरा च ग्रहकृत्येषु कृपणा कलहप्रिया एवं निवसतो प्रेम्णा दम्पत्यो रममाणयोः अर्था कामास्तयोराशन् न सुखाय गृहादिकं पश्चाद्धर्मा समारब्धास्ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दीनेभ्यो यच्छतः सदा धनार्धं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम् एकदा सद्विजो दुःखाद् गृहं त्यक्त्वा वनं गतः मध्याह्ने तृषितो जातस्तडागं समुपेयिवान् पीत्वा जलं निषण्णस्तु प्रजादुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकं नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः यतिरुवाच कथं रोदिषि विप्रत्वं का ते चिन्ता बलीयसी वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणम् ब्राह्मण उवाच किं ब्रवीमि दुःखं पूर्वपापेन सञ्चितं मदीया पूर्वजास्तोऽयं कवोष्णमुपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या द्वेवाद्विजातयः प्रजादुःखेन शून्योऽहं प्राणांस्त्यक्तुमिहागतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चानपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते च मया धेनुः सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्ध्यत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानपत्यस्य किमतो जीवितेन मे इत्युक्त्वा सरुरोदोच्चैस्तत्पार्श्वं दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाभूद्गरीयसी तद्भालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चाद् विप्रमुचे सविस्तरम् यतिरुवाच मुञ्चा ज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यज संसारवासनां शृणु विप्र मया तेद्य प्रारब्धं तु विलोकितं सप्तजन्मावधि तव पुत्रो नैव च सन्तते सगरो दुःखं वापाङ्गपुरा यथा रे मुञ्चाद्य कुटुम्बाशां सन्न्यासे सर्वथा सुखं ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत्यजाम्यहं प्राणांस्त्वदग्रे शोकमूर्छितः पुत्रादिसुखहीनोऽयं सन्न्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत्स तपोधनः चित्रकेतुरगतः कष्टं विधिलेखविमार्जनात् न यास्यसि सुखं पुत्राद्यथा दैव हतोद्यमः अतो हठेन युक्तोषि ह्यर्थिनं हि वदाम्यहम् तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयादानम् एकभक्तं तु भोजनं वर्षावधिस्त्रिया कार्यं तेन पुत्रोऽति निर्मलः एवमुक्त्वा ययो योगी विप्रस्तु गृहमागतः पत्न्या पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिला तस्य सख्यग्रे चरुरोदः अहो चिन्ता ममोत्पन्ना
फलं चाहं न भक्षये। फलभक्षेण गर्भा स्याद् गर्भेणोदरवृद्धिता। स्वल्पभक्षं ततो शक्तिर्गृहकार्यं कथं भवेत्। दैवाद् घाटी व्रजेद् ग्रामे पलायेद् गर्भिणी कथं। शुकवन्निवश्येद् गर्भस्तं कुक्षे कथमुत्सृजेत्। तिर्यक्चेदागतो गर्भस्तदा मे मरणं भवेत्। प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे। मन्दायां मयि सर्वस्वं ननान्दा संहरेत्तदा। सत्यशौचादिनियमो दुराराध्यः स दृश्यते। लालने पालने दुःखं प्रसूतायाश्च वर्तते। वन्ध्या वा विधवा नारी सुखनी चेति मे मतिः। एवं कुतर्कयोगेन तत्फलं नैव भक्षितं। पत्या पृष्टं फलं भुक्तं चेति तयेरितम्। एकदा भगिनी तस्यात् तद्गृहं स्वेच्छया गता। तदग्रे कथितं सर्वं चिन्तेयं महतीहि मे। दुर्बला तेन दुःखेन यनुजे करवाणि किं। सा ब्रवीन् मम गर्भोऽस्ति तं दास्यामि प्रसूतितः। तावत्कालं सगर्भेव गुप्ता तिष्ठ गृहे सुखं। वित्तं त्वं मत्पतेर्यच्छ स ते दास्यति बालकम्। षाण्मासिको मृतो बाल इति लोको वदिष्यति। तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे। फलमर्पयधेन वै त्वं परीक्षार्थं तु साम्प्रतं। तत्तदाचरितं सर्वं तथैव स्त्रीस्वभावतः। अथ कालेन सा नारी प्रसूतां बालकं तदा। आनीय जनको बालं रहस्ये धुन्धुलीं ददौ। तया च कथितं भर्त्रे प्रसूतः सुखमर्भकः। लोकस्य सुखमुत्पन्नम् आत्मदेव प्रचोदयात्। ददौ दानं द्विजातिभ्यो जातकर्म विधाय च। गीतवादित्रघोषोऽभूत् तद्वारे मङ्गलं बहु। भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम। अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकम्। मत्स्वसुश्च प्रसूताया मृतो बालस्तु वर्तते। तामाकार्य गृहे रक्ष सा तेर्भं पोषयिष्यति। पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे। पुत्रस्य धुन्धुकारेति नाम मात्रा प्रतिष्ठितं। त्रिमासे निर्गते चाथ सा धेनुः शुशुवेर्भकं। सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं। दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे। मत्वाश्चर्यं जनाः सर्वे दिद्रक्षार्थं समागताः। भाग्योदयोऽधुना जात आत्मदेवस्य पश्यत। धेन्वा बालः प्रसूतस्तु देवरूपीति कौतुकम्। न ज्ञातं तद्रहस्यं तु केनापि विधियो गतः। गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत्। कियत्कालेन तौ जातौ तरुणो तनया बुभौ। गोकर्णः पण्डितो ज्ञानी धुन्धुकारी महाखलः। स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः। दुष्परिग्रहकर्ता च शवहस्तेन भोजनं। चौरः सर्वजनद्वेषी परवेश्मप्रदीपकः। लालनायार्भकान् धृत्वा सद्यः कूपे न्यपातयत्। हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः। चाण्डालाभिर्तो नित्यं पाशहस्तः सुसङ्गतः। तेन वेश्याकुसङ्गेन पितृं वित्तं तु नाशितम्। एकदा पितरौ ताड्य पात्राणि स्वयमाहरत्। तत्पिता कृपणः प्रोच्चैर्धनहीनो रुरोधः। वन्ध्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः।
क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणांस् त्यजामि दुःखेन हा कष्टं मम संस्थितं। तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन्। असारः खलु संसारो दुःखरूपी विमोहकः सुतः कस्य धनं कस्य स्नेहवान् ज्वलते निशम्। न चेन्द्रस्य सुखं किंचिन् न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः। मुञ्चा ज्ञानं प्रजारूपं मोहतो नरके गतिः निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज। तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम्। अन्धकूपे स्नेहपाशे बद्धः पङ्गुरहं शठः कर्मणा पतितो नूनं मामुद्धर दयानिधे। गोकर्ण उवाच देहेऽस्थिमांशरुधिरेऽभिमतिं त्यज त्वं जायाशुतादिषु सदा ममतां विमुञ्च। पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भवभक्तिनिष्ठः। धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णाम्। अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवाकथारसमहो नितरां पिबत्वम्। एवं सुतोक्तिवशतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतषष्टिवर्षः। युक्तो हरेरनुदिनं परिचर्ययाशौ श्रीकृष्णमापनियतं दशमस्य पाठात्। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः। बोलिए श्री कृष्ण भगवान की जय। श्री वृंदावन बिहारी लाल की जय। श्री राधा वल्लभ लाल की जय। श्री सद्गुरुदेव भगवान की जय। जय श्री राधे श्याम।